क्षेत्रपालकाय नमः वास्तुपुरुषाय नमः मृत्युंजयाय नमः धन्वन्तरिये नमः मन्युर्देवताय नमः आंजनेयाय नमः गुरुनन्दाय नमः इंद्राय नमः अग्नये नमः वरुणाय नमः अग्नये नमः यमाय नमः निरुद्धाय नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ओटपुरुषाय नमः पृथ्वीये नमः सूर्याय नमः चन्द्राय नमः अंगारकाय नमः बुधाय नमः बृहस्पतये नमः शुक्राय नमः शनैश्चराय नमः राहवे नमः केतवे नमो नमः नानाविधपरिमलयुक्ता पुष्पाक्षतपूजां समर्पयामि। నీదయని విభూతిగా పుయ్యరన ఒంటికి నన్నింకొక నందిగా ఊడెయ్యి నీ ఘాటికి ఏ జనుమ పుణ్యమో నిన్ను చేరుకుంటిరా